श्रीगणेशाय नमः। अथ श्री नारायणहृदयस्तोत्र विनियोगः। अस्य श्री नारायण हृदयस्तोत्र महामन्त्रस्य ब्रह्मा ऋषिः, अनुष्टुप् छन्दः, नारायणो देवता, नारायणप्रीत्यर्थे पाठे विनियोगः। उद्यदादित्यसङ्काशं पीतवासं चतुर्भुजं शङ्खचक्रगदापाणिं ध्याये लक्ष्मीपतिं हरिम्। ॐ नारायणः परं ज्योतिरात्मा नारायणः परः, नारायणः परं ब्रह्म नारायण नमोऽस्तु ते। नारायणः परो देवो धाता नारायणः परः, नारायणः परो धाता नारायण नमोऽस्तु ते। नारायणः परं धाम ध्यानं नारायणः परः, नारायणपरो धर्मो नारायण नमोऽस्तु ते। नारायणः परो देवो विद्या नारायणः परः, विश्वं नारायणः साक्षान् नारायण नमोऽस्तु ते। नारायणाद्विधिर्जातो जातो नारायणाद्भवः, जातो नारायणादिन्द्रो नारायण नमोऽस्तु ते। रविर्नारायणस्तेजः चन्द्रो नारायणो महा, वह्निर्नारायणः साक्षात् नारायण नमोऽस्तु ते। नारायण उपास्यः स्यात् गुरुर्नारायणः परः, नारायणः परो बोधो नारायण नमोऽस्तु ते। नारायणः फलं मुख्यं सिद्धिर्नारायणः सुखं, हरिर्नारायणः शुद्धिर्नारायण नमोऽस्तु ते। निगमा वेदितानन्त कल्याण गुणवारिधे नारायण नमस्तेस्तु नरकार्णवतारक। जन्म मृत्यु जरा व्याधि पारतन्त्र्यादिभिः सदा दोषैर्सृष्टिरूपाय नारायण नमोऽस्तु ते। वेदशास्त्रार्थ्यं विज्ञान साध्यभक्त्येकगोचर नारायण नमस्तेस्तु मामुद्धर भवार्णवात्। नित्यानन्दमहोदार परात्पर जगत्पते नारायण नमस्तेस्तु मोक्षसाम्राज्यदायिने। आब्रह्मस्तं पर्यन्तमखिलात्म महाश्रय सर्वभूतात्मभूतात्मन् नारायण नमोऽस्तु ते। पालिताशेषलोकाय पुण्यश्रवणकीर्तन नारायण नमस्तेस्तु प्रलयोदकसायिने। निरस्तसर्वदोषाय भक्त्यादिगुणदायिने नारायण नमस्तेस्तु त्वां विना नहि मे गतिः। धर्मार्थकाममोक्षाख्य पुरुषार्थप्रदायिने नारायण नमस्तेस्तु पुनस्तेस्तु नमो नमः। नारायण त्वमेवासि दहराख्ये हृदि स्थितः प्रेरिता प्रेयमाणानां त्वया प्रेरितमानसः। त्वदाज्ञां शिरसा कृत्वा भजामि जनपावनं नानोपासनमार्गाणां भवकृद्भावबोधकः। भावार्थकृतभवातीतो भवसौख्यप्रदो मम त्वन्मायामोहितं विश्वं त्वयैव परिकल्पितम्। त्वदधिष्ठानमात्रेण सा वै सर्वार्थकारिणी त्वमेव तां पुरस्कृत्य मम कामान् समर्थय। न मे त्वदन्यस्त्रातास्ति त्वदन्यन्न हि दैवतं त्वदन्यं न हि जानामि पालकं पुण्यवर्धनम्। यावत् सांसारिको भावो। मनस्थो भावनात्मकः। तावत् सिद्धिर्भवेत् साध्या सर्वदा सर्वदा विभो। पापिनामहमेकाग्रो दयालूनां त्वमग्रणिः। दयनीयो मदन्योऽस्ति तव कोऽत्र जगत्त्रये। त्वयाहं नैव शिष्टश्चेत् न स्यात् तव दयालुता। आमयो वा न शिष्टश्चेत् दोषधस्य वृथोदयः। पापसङ्गपरिश्रान्तः पापात्मा पापरूपधिक्। त्वदन्यः कोऽत्र पापेभ्यः त्रातास्ति जगतीतले। त्वमेव माता च पिता त्वमेव, त्वमेव बन्धुश्च सखा त्वमेव, त्वमेव विद्या द्रविणं त्वमेव, त्वमेव सर्वं मम देव देव। प्रार्थना दशकं चैव मूलाष्टकमतः परं। यः पठेत् शृणुयात् नित्यं तस्य लक्ष्मीः स्थिरा भवेत्। नारायणस्य हृदयं सर्वाभीष्टफलप्रदं लक्ष्मीहृदयकं स्तोत्रं यदि चेदद्विना कृतं तत्सर्वं निष्फलं प्रोक्तं लक्ष्मीः क्रुध्यते सर्वदा। एतत् सङ्कलितं स्तोत्रं सर्वाभीष्टफलप्रदम्। जपेत् सङ्कलितं कृत्वा सर्वाभीष्टमवाप्नुयात्। नारायणस्य हृदयम् आदौ जप्त्वा ततः परम्। लक्ष्मीहृदयकं स्तोत्रं जपेन्नारायणं पुनः। पुनर्नारायणं जप्त्वा पुनर्लक्ष्मीनुतिं जपेत्। तद्वद्धोमादिकं कुर्यात् देतत् सङ्कलितं शुभम्। एवं मध्ये द्विवारेण जपेत् सङ्कलितं शुभम्। लक्ष्मीहृदयके स्तोत्रे सर्वमन्यत् प्रकाशितं सर्वान् कामान् वाप्नोति आधिव्याधिभयं हरेत्। गोप्यमेतत् सदा कुर्यात् न सर्वत्र प्रकाशयेत् इति गुह्यतमं शास्त्रं प्रोक्तं ब्रह्मादिभिः पुरा। लक्ष्मीहृदयप्रोक्तेन विधिना साधयेत् सुदे। तस्मात् सर्वप्रयत्नेन साधयेत् गोपयेत् सुदे। यत्र तत्पुस्तकं तिष्ठेत् लक्ष्मीनारायणात्मकं भूतपैशाच वेताल भयं नैव तु सर्वदा। भृगुवारे तथा रात्रौ पूजयेत् पुस्तकद्वयं सर्वदा सर्वदा स्तुत्यं गोपयेत् साधयेत् सुदे। गोपनात् साधनाल्लोके धन्यो भवति तत्त्वतः। आदिदेवं जगत् कारणं श्रीधरं लोकनाथं विभुं व्यापकं शङ्करं सर्वभक्तिष्टदं मुक्तिदं माधवं सत्यनारायणं विष्णुमीशं भजे। सर्वदा लोककल्याणपारायणं देवगोविप्ररक्षार्थसद्विग्रहं दीनहीनात्मभक्ताश्रयं सुन्दरं सत्यनारायणं विष्णुमीशं भजे। दक्षिणे यस्य गङ्गा शुभा शोभते राजते सारमायस्य वामे सदा। यः प्रसन्नाननो भाति भव्यच्युतं सत्यनारायणं विष्णुमीशं भजे। सङ्कटे सङ्गरे यं जनः सर्वदा स्वात्मभेनाशनाय स्मरेत् पीडितः। पूर्णकृत्यो भवेत् यत्प्रसादाच्युतं सत्यनारायणं विष्णुमीशं भजे। वाञ्छितं दुर्लभं यो ददाति प्रभो साधवे स्वात्मभक्ताय भक्तिप्रियः। सर्वभूताश्रयं तं हि विश्वम्भरं सत्यनारायणं विष्णुमीशं भजे। ब्राह्मणः साधु वैश्यशतुङ्गध्वजो ये भवन् विश्रुता यस्य भक्त्यामरा। लीलया यस्य विश्वं ततं तं विभुं सत्यनारायणं विष्णुमीशं भजे। येन चा ब्रह्मबालतृणं धार्यते सृज्यते पाल्यते सर्वमेतज्जगत्। भक्तभावप्रियं श्रीदयासागरं सत्यनारायणं विष्णुमीशं भजे। सर्वकामप्रदं सर्वदा सत्प्रियं वन्दितं देववेन्द्रैर्मुनीन्द्रार्चितं। पुत्रपौत्रादिसर्वेष्टदं शाश्वतं सत्यनारायणं विष्णुमीशं भजे। अष्टकं सत्यदेवस्य भक्त्या नरः भावयुक्तो मुदाय स्त्रिसन्ध्यं पठेत्। तस्य नश्यन्ति पापानि तेनाग्निना इन्धनानीव शुष्काणि सर्वाणि वे। उद्यदादित्यसङ्काशं पीतवासं चतुर्भुजं शङ्खचक्रगदापाणिं ध्याये लक्ष्मीपतिं हरेम्। ॐ नारायणः परं ज्योतिरात्मा नारायणः परः नारायणः परं ब्रह्म नारायण नमोऽस्तु ते। नारायणः परो देवो धाता नारायणः परः नारायणः परो धाता नारायण नमोऽस्तु ते। नारायणः परं धाम ध्यानं नारायणः परः नारायण परो धर्मो नारायण नमोऽस्तु ते। नारायणः परो देवो विद्या नारायणः परः विश्वं नारायणः साक्षान् नारायण नमोऽस्तु ते। नारायणाद् विधिर्जातो जातो नारायणाद् भवः जातो नारायणादिन्द्रो नारायण नमोऽस्तु ते। रविर्नारायणस्तेजः चन्द्रो नारायणो महा वह्निर्नारायणः साक्षात् नारायण नमोऽस्तु ते। नारायण उपास्यः स्यात् गुरुर्नारायणः परः नारायणः परो बोधो नारायण नमोऽस्तु ते। नारायणः फलं मुख्यं सिद्धिर्नारायणः सुखं हरिर्नारायणः शुद्धिर्नारायण नमोऽस्तु ते। निगमा वेदितानन्त कल्याण गुणवारिधे नारायण नमस्तेस्तु नरकारणवतारक। जन्म मृत्यु जरा व्याधि पारतन्त्र्यादिभिः सदा दोषैर्स्पृष्टिरूपाय नारायण नमोऽस्तु ते। वेदशास्त्रार्थ्यं विज्ञान साध्यभक्त्येकगोचर नारायण नमस्तेस्तु मामुद्धर भवार्णवात्। नित्यानन्दमहोदार परात्पर जगत्पते नारायण नमस्तेस्तु मोक्षसाम्राज्यदायिने। आब्रह्मस्तं पर्यन्तमखिलात्म महाश्रय सर्वभूतात्मभूतात्मन् नारायण नमोऽस्तु ते। पालिताशेषलोकाय पुण्यश्रवणकीर्तन नारायण नमस्तेस्तु प्रलयोदकसायिने। निरस्तसर्वदोषाय भक्त्यादिगुणदायिने नारायण नमस्तेस्तु त्वां विना नहि मे गतिः। धर्मार्थकाममोक्षाख्य पुरुषार्थप्रदायिने नारायण नमस्तेस्तु पुनस्तेस्तु नमो नमः। नारायण त्वमेवासि दहराख्ये हृदि स्थितः प्रेरिता प्रेयमाणानां त्वया प्रेरितमानसः। त्वदाज्ञां शिरसा कृत्वा भजामि जनपावनं नानोपासनमार्गाणां भवकृद् भावबोधकः। भावार्थकृतभवातीतो भवसौख्यप्रदो मम त्वन्मायामोहितं विश्वं त्वयैव परिकल्पितं। त्वदधिष्ठानमात्रेण सा वै सर्वार्थकारिणी त्वमेव तां पुरस्कृत्य मम कामान् समर्थय। न मे त्वदन्यस्त्रातास्ति त्वदन्यन्न हि दैवतं त्वदन्यं न हि जानामि पालकं पुण्यवर्धनम्। यावत् सांसारिको भावो मनस्थो भावनात्मकः तावत् सिद्धिर्भवेत् साध्या सर्वदा सर्वदा विभो। पापिनामहमेकाग्रो दयालूनां त्वमग्रणिः दयनीयो मदन्योऽस्ति तव कोऽत्र जगत्त्रये। त्वयाहं नैव शिष्टश्चेत् न स्यात् तव दयालुता आमयो वा न शिष्टश्चेत् दोषधस्य वृथोदयः। पापसङ्गपरिश्रान्तः पापात्मा पापरूपधिक् त्वदन्यः कोऽत्र पापेभ्यः त्रातास्ति जगतीतले। त्वमेव माता च पिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं मम देव देव। प्रार्थना दशकं चैव मूलाष्टकमतः परं यः पठेत् शृणुयात् नित्यं तस्य लक्ष्मीः स्थिरा भवेत्। नारायणस्य हृदयं सर्वाभीष्टफलप्रदं लक्ष्मीहृदयकं स्तोत्रं यदि चैतद्विना कृतं तत्सर्वं निष्फलं प्रोक्तं लक्ष्मीः क्रुध्यते सर्वदा। एतत्सङ्कलितं स्तोत्रं सर्वाभीष्टफलप्रदम्। जपेत् सङ्कलितं कृत्वा सर्वाभीष्टमवाप्नुयात् नारायणस्य हृदयम् आदौ जप्त्वा ततः परम्। लक्ष्मीहृदयकं स्तोत्रं जपेन्नारायणं पुनः पुनर्नारायणं जप्त्वा पुनर्लक्ष्मीनुतिं जपेत्। तद्वद्धोमादिकं कुर्यात् देतत्सङ्कलितं शुभम् एवं मध्ये द्विवारेण जपेत् सङ्कलितं शुभम्। लक्ष्मीहृदयके स्तोत्रे सर्वमन्यत् प्रकाशितं सर्वान् कामान् वाप्नोति आधिव्याधिभयं हरेत्। गोप्यमेतत् सदा कुर्यात् न सर्वत्र प्रकाशयेत् इति गुह्यतमं शास्त्रं प्रोक्तं ब्रह्मादिभिः पुरा। लक्ष्मीहृदयप्रोक्तेन विधिना साधयेत् सुधे तस्मात् सर्वप्रयत्नेन साधयेत् गोपयेत् सुधे। यत्र तत्पुस्तकं तिष्ठेत् लक्ष्मीनारायणात्मकं भूतपैशाच वेताल भयं नैव तु सर्वदा। भृगुवारे तथा रात्रौ पूजयेत् पुस्तकद्वयं सर्वदा सर्वदा स्तुत्यं गोपयेत् साधयेत् सुधे। गोपनात् साधनाल्लोके धन्यो भवति तत्त्वतः। आदिदेवं जगत् कारणं श्रीधरं लोकनाथं विभुं व्यापकं शङ्करं सर्वभक्तिष्टदं मुक्तिदं माधवं। सत्यनारायणं विष्णुमीशं भजे। सर्वदा लोककल्याणपारायणं देवगोविप्ररक्षार्थसद्विग्रहं दीनहीनात्मभक्ताश्रयं सुन्दरं सत्यनारायणं विष्णुमीशं भजे। दक्षिणे यस्य गङ्गा शुभा शोभते राजते सारमायस्य वामे सदा। यः प्रसन्नाननो भाति भव्यच्यतं सत्यनारायणं विष्णुमीशं भजे। सङ्कटे सङ्गरे यं जनः सर्वदा स्वात्मभेनासनाय स्मरेत् पीडितः। पूर्णकृत्यो भवेत् यत्प्रसादाच्यतं सत्यनारायणं विष्णुमीशं भजे। वाञ्छितं दुर्लभं यो ददाति प्रभो साधवे स्वात्मभक्ताय भक्तिप्रियः। सर्वभूताश्रयं तं हि विश्वम्भरं सत्यनारायणं विष्णुमीशं भजे। ब्राह्मणः साधु वैश्यशतुङ्गध्वजो ये भवन् विश्रुतायस्य भक्त्यामरा। लीलया यस्य विश्वं ततं तं विभुं सत्यनारायणं विष्णुमीशं भजे। येन चा ब्रह्मबालतृणं धार्यते सृज्यते पाल्यते सर्वमेतज्जगत्। भक्तभावप्रियं श्रीदयासागरं सत्यनारायणं विष्णुमीशं भजे। सर्वकामप्रदं सर्वदा सत्प्रियं वन्दितं देववेन्द्रैर्मुनीन्द्रार्चितं। पुत्रपौत्रादिसर्वेष्टदं शाश्वतं सत्यनारायणं विष्णुमीशं भजे। अष्टकं सत्यदेवस्य भक्त्या नरः भावयुक्तो मुदायस्त्रिसन्ध्यं पठेत्। तस्य नश्यन्ति पापानि तेनाग्निना इन्धनानीव शुष्काणि सर्वाणि वे। उद्यदादित्यसङ्काशं पीतवासं चतुर्भुजं शङ्खचक्रगदापाणिं ध्याये लक्ष्मीपतिं हरेम्। ॐ नारायणः परं ज्योतिरात्मा नारायणः परः नारायणः परं ब्रह्म नारायण नमोऽस्तु ते। नारायणः परो देवो धाता नारायणः परः नारायणः परो धाता नारायण नमोऽस्तु ते। नारायणः परं धाम ध्यानं नारायणः परः नारायण परो धर्मो नारायण नमोऽस्तु ते। नारायणः परो देवो विद्या नारायणः परः विश्वं नारायणः साक्षान् नारायण नमोऽस्तु ते। नारायणाद् विधिर्जातो जातो नारायणाद्भवः जातो नारायणादिन्द्रो नारायण नमोऽस्तु ते। रविर्नारायणस्तेजः चन्द्रो नारायणो महा वह्निर्नारायणः साक्षात् नारायण नमोऽस्तु ते। नारायण उपास्यः स्यात् गुरुर्नारायणः परः नारायणः परो बोधो नारायण नमोऽस्तु ते। नारायणः फलं मुख्यं। सिद्धिर्नारायणः सुखं हरिर्नारायणः शुद्धिर्नारायण नमोऽस्तु ते। निगमा वेदितानन्त कल्याण गुणवारिधे नारायण नमस्तेस्तु नरकार्णवतारक। जन्म मृत्यु जरा व्याधि पारतन्त्र्यादिभिः सदा दोषैर्स्पृष्टरूपाय नारायण नमोऽस्तु ते। वेदशास्त्रार्थ्यं विज्ञान साध्यभक्त्येकगोचर नारायण नमस्तेस्तु मामुत्तर भवार्णवात्। नित्यानन्दमहोदार परात्पर जगत्पते नारायण नमस्तेस्तु मोक्षसाम्राज्यदायिने। आब्रह्मस्तं पर्यन्तमखिलात्म महाश्रय सर्वभूतात्मभूतात्मन् नारायण नमोऽस्तु ते। पालिताशेषलोकाय पुण्यश्रवणकीर्तन नारायण नमस्तेस्तु प्रलयोदकसायिने। निरस्तसर्वदोषाय भक्त्यादिगुणदायिने नारायण नमस्तेस्तु त्वां विना नहि मे गतिः। धर्मार्थकाममोक्षाख्य पुरुषार्थप्रदायिने नारायण नमस्तेस्तु पुनस्तेस्तु नमो नमः। नारायण त्वमेवासि दहराख्ये हृदि स्थितः प्रेरिता प्रेयमाणानां त्वया प्रेरितमानसः। त्वदाज्ञां शिरसा कृत्वा भजामि जनपावनं नानोपासनमार्गाणां भवकृद्भावबोधकः। भावार्थकृतभवातीतो भवसौख्यप्रदो मम त्वन्मायामोहितं विश्वं त्वयैव परिकल्पितं। त्वदधिष्ठानमात्रेण सा वै सर्वार्थकारिणी त्वमेव तां पुरस्कृत्य मम कामान् समर्थय। न मे त्वदन्यस्त्रातास्ति त्वदन्यन्न हि दैवतं त्वदन्यं न हि जानामि पालकं पुण्यवर्धनम्। यावत् सांसारिको भावो मनस्थो भावनात्मकः तावत् सिद्धिर्भवेत् साध्या सर्वदा सर्वदा विभो। पापिनामहमेकाग्रो दयालूनां त्वमग्रणिः दयनीयो मदन्योऽस्ति तव कोऽत्र जगत्त्रये। त्वयाहं नैव शिष्टश्चेत् न स्यात् तव दयालुता आमयो वा न शिष्टश्चेत् दोषधस्य वृथोदयः। पापसङ्गपरिश्रान्तः पापात्मा पापरूपधिक् त्वदन्यः कोऽत्र पापेभ्यः त्रातास्ति जगतीतले। त्वमेव माता च पिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं मम देव देव। प्रार्थना दशकं चैव मूलाष्टकमतः परं यः पठेत् शृणुयात् नित्यं तस्य लक्ष्मीः स्थिरा भवेत्। नारायणस्य हृदयं सर्वाभीष्टफलप्रदं लक्ष्मीहृदयकं स्तोत्रं यदि चैतद्विना कृतं तत्सर्वं निष्फलं प्रोक्तं लक्ष्मीः क्रुध्यते सर्वदा। एतत् सङ्कलितं स्तोत्रं सर्वाभीष्टफलप्रदम्। जपेत् सङ्कलितं कृत्वा सर्वाभीष्टमवाप्नुयात्। नारायणस्य हृदयम् आदौ जप्त्वा ततः परम्। लक्ष्मीहृदयकं स्तोत्रं जपेन्नारायणं पुनः पुनर्नारायणं जप्त्वा पुनर्लक्ष्मीनुतिं जपेत्। तद्वद्धोमादिकं कुर्यात् देतत्सङ्कलितं शुभम्। एवं मध्ये द्विवारेण जपेत् सङ्कलितं शुभम्। लक्ष्मीहृदयके स्तोत्रे। सर्वमन्यत् प्रकाशितं सर्वान् कामान् वाप्नोति आधिव्याधिभयं हरेत्। गोप्यमेतत् सदा कुर्यात् न सर्वत्र प्रकाशयेत् इति गुह्यतमं शास्त्रं प्रोक्तं ब्रह्मादिभिः पुरा। लक्ष्मीहृदयप्रोक्तेन विधिना साधयेत् सुदे तस्मात् सर्वप्रयत्नेन साधयेत् गोपयेत् सुदे। यत्र तत्पुस्तकं तिष्ठेत् लक्ष्मीनारायणात्मकं भूतपैशाच वेताल भयं नैव तु सर्वदा। भृगुवारे तथा रात्रौ पूजयेत् पुस्तकद्वयं सर्वदा सर्वदा स्तुत्यं गोपयेत् साधयेत् सुदे। गोपनात् साधनाल्लोके धन्यो भवति तत्त्वतः। आदिदेवं जगत् कारणं श्रीधरं लोकनाथं विभुं व्यापकं शङ्करं सर्वभक्तिष्टदं मुक्तिदं माधवं सत्यनारायणं विष्णुमीशं भजे। सर्वदा लोककल्याणपारायणं देवगोविप्ररक्षार्थसद्विग्रहं दीनहीनात्मभक्ताश्रयं सुन्दरं सत्यनारायणं विष्णुमीशं भजे। दक्षिणे यस्य गङ्गा शुभा शोभते राजते सारमायस्य वामे सदा। यः प्रसन्नाननो भाति भव्यच्युतं सत्यनारायणं विष्णुमीशं भजे। सङ्कटे सङ्गरे यं जनः सर्वदा स्वात्मभेनाशनाय स्मरेत् पीडितः। पूर्णकृत्यो भवेत् यत्प्रसादाच्युतं सत्यनारायणं विष्णुमीशं भजे। वाञ्छितं दुर्लभं यो ददाति प्रभो साधवे स्वात्मभक्ताय भक्तिप्रियः। सर्वभूताश्रयं तं हि विश्वम्भरं सत्यनारायणं विष्णुमीशं भजे। ब्राह्मणः साधु वैश्यशतुङ्गध्वजो ये भवन् विश्रुतायस्य भक्त्यामरा। लीलया यस्य विश्वं ततं तं विभुं सत्यनारायणं विष्णुमीशं भजे। येन चा ब्रह्मबालतृणं धार्यते सृज्यते पाल्यते सर्वमेतज्जगत्। भक्तभावप्रियं श्रीदयासागरं सत्यनारायणं विष्णुमीशं भजे। सर्वकामप्रदं सर्वदा सत्प्रियं वन्दितं देववेन्द्रैर्मुनीन्द्रार्चितं पुत्रपौत्रादिसर्वेष्टदं शाश्वतं सत्यनारायणं विष्णुमीशं भजे। अष्टकं सत्यदेवस्य भक्त्या नरः भावयुक्तो मुदाय स्त्रिसन्ध्यं पठेत्। तस्य नश्यन्ति पापानि तेनाग्निना इन्धनानीव शुष्काणि सर्वाणि वे।